ओदेनं गोपा अभिसन्नविसन्नुतहाञ्जः सलितो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेडुके ततो जयस्य सर्वानो अन्तेभ्यो करन् नमः प्रमुञ्च धन्मन समयो राज्यो जामो जासते हसे कवः भगवो भवा विजन्तनः कपदिनो विकल्यो वानवान् उदय। बभूवते तनो दयास्मान् परिते धन्वनो हेन्द्रस्वामृतु विश्वतः अतो जयकुरुषवार्यस्मन्निरेहितं सहस्रार्थपते कुजे निषेधकल्याणाम् मुखाशिवो नः सुमना भवा नमस आयुधायानाथताय विष्णवे भाभ्यामुदते नमो बाहुभ्यां तव धन्मने मानो महन्तमुतमानो अर्वकं मानो चन्तमुतमानो चितं मानो वदेति करं मोच मातरं मानः प्रियासनवो ऋतवीकः मानसो तमये माना आयुकि मानो गोकुमानो अग्रे गुरेक मानो वीरारुद्भामिनो सदमिद्वा हवामहे नमः सम्भवाय च मयो शङ्कराय च महे नमो नमः भवे भवे नादि भवे भवस्य माम् वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कल्पिकणाय नमो बलिपिकणाय नमो बलाय नमो सर्वभूतमनाय नमो मनोमनाय नमः घोरेभ्यो नभोरेभ्यो घोरघोरभ्यो।